त्रिजातिषु न्यूनं सम्पूर्णताञ्जातिसद्यो वन्देतमच्युतम् मन्त्रहीनं त्रिजाहीनं भक्तिहीनं परमेश्वर यद्धुतं तु मया देव परिपूर्णं ततस्तु मे सर्वे एल्लरू हेळि अनेन अस्माभिः अन्योन्य साहाय्येन अस्याः अमृतायाः सुचुकी योको नाम्न्याः शाश्वत शिवलोक अवाप्त्यर्थं मोक्षार्थं अमृतत्व सिद्ध्यर्थम् अस्माभिः कृता रुद्रहोमा तिलहोमा मोक्षप्रदायक तिलहोम कर्मण यज्ञरूपी परमेश्वरः प्रीयता शाश्वत शिवलोक अवाप्तिरस्तो मंगलानि भवन्तो। ओम दत्सते।